सुप्रभातं सर्वेभ्यः। गतपर्याये वयं सुभाषितानाम् अर्थं ज्ञातवन्तः। अद्य अस्मिन् वर्गे अनुवादपद्धतिः इति विषये ज्ञास्यामः। आदौ मङ्गलं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। तत्रादौ धातूनां धातुरूपाणि कण्ठस्थं कुर्मः। अद्य कृधातोः परस्मैपदी आत्मनेपदरूपाणि पश्यामः। अमृतारां भगिनी। नमस्ते भगिनी। नमस्ते। नमस्ते। कृधातोः श्रूयते? Can you hear me? Okay. Yeah, I can hear you. श्रूयते। कृधातोः लट्लकारपरस्मैपदरूपाणि। कृधातोः लट्लकारपरस्मैपदरूपाणि। करोति कुरुतः कुर्वन्ति। करोति कुरुतः कुर्वन्ति। करोषि कुरुथः कुरुथा। करोषि कुरुतः कुरुथ। करोमि कुर्वः कुर्मः। करोमि कुर्वः कुर्मः। अग्रिममपि कृधातोः लृट्लकारपरस्मैपदरूपाणि। कृधातोः लट्लकारपरस्मैपदरूपाणि। करिष्यति करिष्यतः करिष्यन्ति। करिष्यति करिष्यतः करिष्यन्ति। करिष्यसि करिष्यथः करिष्यथ। करिष्यसि करिष्यतः करिष्यतः। करिष्यामि करिष्यावः करिष्यामः। करिष्यामि करिष्यावः करिष्यामः। धन्यवादः भगिनी। धन्यवादः। हिमांशी भगिनी। राम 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 मैम। राम राम राम। कृधातोः लोट्लकारपरस्मैपदरूपाणि। कृधातोः लोट्लकारपरस्मैपदरूपाणि। करोतु कुरुतात् कुरुतां कुर्वन्तु। करोतु कुरुतात् कुरुतां कुर्वन्तु। कुरु कुरुतात् कुरुतं कुरुत। कुरु कुरुतात् कुरुतं कुरुत। करवाणि करवाव करवाम। करवाणि करवाव करवाम। कृधातोः लङ्लकारपरस्मैपदरूपाणि। कृधातोः लङ्लकारपरस्मैपदरूपाणि। अकरोत् अकुरुताम् अकुर्वन्। अकरोत् अकुरुताम् अकुर्वन्। अकरोः अकुरुतम् अकुरुत। अकरोः अकुरुतम् अकुरुत। अकरवम् अकुर्व अकुर्म। अकरवम् अकुर्व अकुर्म। धन्यवादः भगिनी। धन्यवादः। कोऽहं महोदय। नमो नमः भगिनी। नमो नमः। कृधातोः विधिलिङ्लकारपरस्मैपदरूपाणि। कृधातोः विधिलिङ्लकारपरस्मैपदरूपाणि। कुर्यात् कुर्यातां कुर्युः।
कुर्यात् कुर्यातां कुर्युः कुर्यात् कुर्याः कुर्यातां कुर्युः कुर्याः कुर्या कुर्यात् पाठयामि sorry अनुवदतु हाँ कुर्याः कुर्यातं कुर्यात कुर्याः कुर्यातं कुर्यात् कुर्यां कुर्याव कुर्याम कुर्यां कुर्याव कुर्याम इतः परम् द्वे वारं आत्मनेपदरूपाणि पठितुं पश्यामः आम् अभ्याससन्दर्भे तथा अभ्यासं कृत्वा कुर्मः कृ धातोः लट् लकार आत्मनेपदरूपाणि कृ धातोः लट् लकार आत्मनेपदरूपाणि कृ धातोः कुरुते लट् लकार ओके सॉरी कुरुते कुरुते कुर्वाते कुर्वते कुरुते कुर्वाते कुर्वते कुरुते कुर्वाते कुर्वते कुरुषे कुर्वाथे कुरुध्वे कुरुषे कुर्वाथे कुरुध्वे कुरुषे कुर्वाथे कुरुध्वे कुर्वे कुर्वहे कुर्महे कुर्वे कुर्वहे कुर्महे कुर्वे कुर्वहे कुर्महे धन्यवादः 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 अग्रे स्वर्णा भगिनी राम राम भगिनी राम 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 कृ धातोः लृट् लकार आत्मनेपदरूपाणि कृ धातोः लट् लकार आत्मनेपदरूपाणि करिष्यते करिष्येते करिष्यन्ते करिष्यते करिष्येते करिष्यन्ते करिष्यसे करिष्येथे करिष्यध्वे करिष्यसे करिष्येथे करिष्यध्वे करिष्ये करिष्यावहे करिष्यामहे करिष्ये करिष्यावहे करिष्यामहे कृ धातोः लोट् लकार आत्मनेपदरूपाणि कृ धातोः लोट् लकार आत्मनेपदरूपाणि कुरुतां कुर्वातां कुर्वताम् कुरुतां कुर्वातां कुर्वताम् कुरुष्व कुर्वाथां कुरुध्वम् कुरुष्व कुर्वाथां कुरुध्वम् करवै करवावहै करवामहै करवै करवावहै करवामहै धन्यवादः भगिनी धन्यवादः सुब्रह्मण्यन् महोदय राम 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 भगिनी राम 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 कृ धातोः लङ् लकार आत्मनेपदरूपाणि कृ धातोः लङ् लकार आत्मनेपदरूपाणि अकुरुत अकुर्वाताम् अकुर्वत अकुरुत अकुर्वा अकुर्वताम् अकुर्वत अकुरुथाः अकुर्वाथाम् अकुरुध्वम् अकुरुथाः अकुर्वाथाम् अकुरुध्वम् अकुर्वि अकुर्वहि अकुर्महि अकुर्वि अकुर्वहि अकुर्महि कृ धातोः विधिलिङ् लकार आत्मनेपदरूपाणि कृ धातोः विधिलिङ् लकार आत्मनेपदरूपाणि कुर्वीत कुर्वीयातां कुर्वीरन् कुर्वीत कुर्वीयातां कुर्वीरन् कुर्वीथाः कुर्वीयाथां कुर्वीध्वम् कुर्वीथाः कुर्वीयाथां कुर्वीध्वम् कुर्वीय कुर्वीवहि कुर्वीमहि कुर्वीय कुर्वीवहि कुर्वीमहि धन्यवादः महोदय धन्यवादः भगिनी एवं कृ धातोः
परस्मैपदरूपाणि आत्मनेपदरूपाणि च अद्य ज्ञातवन्तः। अस्माभिः इदानीं विद्यमान पाठ्यक्रमे किं किम् अधीतं तत्र किं किं ज्ञातम् इति एकवारं पश्यामः। भाषाभ्यासः, सन्धिः, पदसङ्ग्रहः, चाटुश्लोकाः, अन्वयक्रमः, समस्या, सुभाषितम् एवं शब्दरूपाणि, धातुरूपाणि च ज्ञातवन्तः। तत्र धातुरूपाणि इतोपि तत्र पाठ्यक्रमे विद्यमानेषु इतोपि त्रयाणां धातूनां रूपाणि अस्माभिः ज्ञातव्यानि। शब्दान् प्रायः 50 अधिकान् शब्दान् वयं पठितवन्तः। पुनरावर्तनं कुर्मः तेषां सर्वेषां शब्दानाम्। एवम् उक्तयः, अनुवादपद्धतिः, काव्यकथा इति एते अंशाः अवशिष्टाः। तत्र अनुवादपद्धतिः इति यः भागः अस्ति तं भागम् अद्य पश्यामः। कथं भवति, अनुवादः नाम कः इत्यादि पश्यामः। अनुवादः नाम कः इति प्रश्नः भवति। अनुवादः नाम इदानीं भाषाद्वयमस्ति। एकस्यां भाषायां यत् वाक्यम् अथवा यत्किमपि प्रतिपादनं कृतमस्ति चेत् तस्य अन्यस्यां भाषायां कथनम् अथवा लेखनम् अनुवादः इति उच्यते। आङ्ग्लभाषायां ट्रान्स्लेशन् इति वदामः। अत्र भाषाद्वयं मुख्यम् अत्र अपेक्षितम्। यदि भाषाद्वयम् इति एकस्याः भाषायाः वाक्यानि अपरस्यां भाषायाम् अनुवादं कुर्मः, अतः द्वयोः भाषयोः अपेक्षता अस्ति एव। तेन सह भाषाद्वये अपि दक्षता आवश्यकी। कथम् इत्युक्ते तत्र कदाचित् व्याकरणविशेषाः भिन्नाः भवन्ति, अथवा तत्र भाषायाः सौन्दर्यं भिद्यते, वाक्यरचनाक्रमः इत्यादिकं भिन्नं भवति। अग्रे कथम् इति पश्यामः तत्। एवं तत्र अनुवादे प्रकारद्वयम् अस्ति। के ते इति चेत् शब्दानुवादः, भावानुवादः इति। शब्दानुवादः, so if you take one sentence and we have to translate the words as it is. इदानीं रामः वनं गच्छति इति अस्ति चेत् रामः let us translate in English. Rama vanam forest, gachati goes. Rama forest goes इति एवं कदाचित् शब्दानुवादः इति भवति। परन्तु अत्र वाक्यस्य सौन्दर्यं नास्ति। अतः वाक्यस्य यथार्थं यदुच्यते सः भावानुवादः इति भवति। कदाचित् तत्र किं भवति, केषाञ्चित् पदानाम् अनुवादं विना अपि वयं वाक्यस्य आशयः कः इति वक्तुं शक्नुमः, सः भावानुवादः इति उच्यते। प्रायः ये एवम् अनुवादं कुर्वन्ति ते भावानुवादः एव मुख्यम् इति वदन्ति। तत्र शब्दानुवादस्य अपेक्षया भावानुवादे एव मुख्यम् उद्देश्यं संस्थाप्य अनुवादः करणीयः इति वदन्ति। एवं तत्र शब्दानुवादः तत्र अधुनैव एकं वाक्यं दृष्टम्। इदानीम् एतानि वाक्यानि यदि संस्कृते अनुवादं कुर्मः तर्हि कथं भवति? यथा अस्ति तथा यदि कुर्मः चेत् अत्र इदानीं so if you observe these sentences, monkey climbs the tree. वानरः monkey climbs आरोहति इति अस्ति the tree वृक्षः। अत्र किम् अस्ति? सर्वत्र किं यथा शब्दः यथा अस्ति तथा तस्य अनुवादः संस्कृतभाषायां कृतमस्ति। कदाचित् तत्र हिन्दी भाषायां क्वचित् उच्यते मक्की का मक्की इति,
सः शब्दानुवादः भवति. By this we cannot understand the sentence, meaning of the sentence. अतः तत्र प्रत्येकं भाषायां कारकम् अथवा विभक्तिः इति कश्चन भवति. So अत्र here if we observe वृक्षः, पाठः, नदी, अत्र सर्वत्र दोषः अस्ति वाक्ये. अतः तत्र समीचीनं रूपं किं भवति? वानरः वृक्षम् आरोहति, बालकः पाठं पठति, सा नदीं तरति इति. एवम् अत्र शुद्धं रूपं भवति. यदा अनुवादं कुर्मः, अनुवादकरणवेलायां एकैकस्याः अपि भाषायाः लेखनक्रमः विद्यते. यथा if we observe here in English the verb kriya always comes in between the subject and object. Monkey climbs iti kriyapadam asti. Parantu संस्कृतभाषायाम् अथवा भारतीयभाषासु क्रियापदं सर्वदा अन्ते भवति. अन्ते भवति. आदौ कर्तृपदं भवति, अन्ते क्रियापदं भवति. आङ्ग्लभाषायां क्रियापदं मध्ये भवति. अपि च संस्कृते प्रायः भारतीयभाषासु अयं क्रमः न स्यात्, परन्तु संस्कृते लेखनक्रमः भिद्यते. यथा अत्र प्रथमवाक्यं पश्यामः, वानरः वृक्षम् आरोहति इति अस्ति. अत्र आकारः स्वरः अस्ति. अतः किं भवति? वृक्षम् इत्यत्र अर्धमकारं लिखामः. परन्तु अत्र यदि स्वरः नास्ति तर्हि पाठम् इति अनुस्वारः एव भवति. एवमेव यत्र कङ्कणं, कङ्कतम् इत्यादि भवति. एवं ईदृशशब्दाः यदा भवन्ति तत्र अनुस्वारस्य अपेक्षया we will use the वर्गास् फिफ्थ लेटर. कवर्गः चेत् ङकारम् उपयोगं कुर्मः, चवर्गः चेत् ङकारः, टवर्गः चेत् नकारः, तवर्गः चेत् नकारः, एवं पवर्गः चेत् मकारम् एवम् उपयोगं कुर्मः. सो लेखनसन्दर्भे एते अंशाः अस्माभिः ज्ञातव्याः. अग्रे किं प्रत्येकं भाषायाः किञ्चित् वैशिष्ट्यं वर्तते. तत् यथा in the vocabulary or in the pronunciation or in the writing, way of writing, यथा इदानीम् आङ्ग्लभाषायाः दृष्टवन्तः. अथवा तत्र पर्यायपदानि क्वचित् बहूनि भवन्ति, क्वचित् अल्पानि भवन्ति. तत्र उदाहरणार्थं आङ्ग्लभाषायां गो इति क्रियापदम् अस्ति. परन्तु यथा उच्चारणानुदृष्ट्या पश्यामः, गो इति संस्कृतभाषायां किं भवति? गोमाता, गो, कौ इति अर्थः भवति. अतः कदाचित् किं श्रुत्वा यदि अनुवादकरणं भवति तदानीम् अवधातव्यं किं वाक्यम् अस्ति, कः तत्र भावः अस्ति इति ज्ञातव्यम्. एवमेव उच्चारणे कदाचित्, so if we take in English, if we take a इत्यस्य उच्चारणं कदाचित् अ इति श्रूयते, कदाचित् so ant, an apple, approve, तत्र सर्वत्र ए इत्यस्य उच्चारणे व्यत्यासः दृश्यते. एवम् एकैकस्याः भाषायाः किं सौन्दर्यं भिन्नं भवति. अतः तत्तत् यदा अनुवादं कुर्मः तस्याः भाषायाः सौन्दर्यम् अस्माभिः रक्षणीयं भवति. अतः एव किम् उच्यते, शब्दानुवादस्य अपेक्षया भावानुवादः एव श्रेष्ठः इति. एवं भावानुवादः यदि क्रियते, भावानुवादकरणवेलायां we have to observe some of the things. What are those? So तत्र संस्कृते विशिष्य लिङ्गव्यवस्था अस्ति, भारतीयभाषासु अपि लिङ्गव्यवस्था अस्ति. वचनव्यवस्था, विभक्तिव्यवस्था
एवं पुरुषव्यवस्था इति संस्कृतभाषायां वयं द्रष्टुं शक्नुमः। तत्र उभयोः भाषयोः किञ्चित् अत्र पश्यामः। किं तत्र प्रत्येकं भाषायाः वैशिष्ट्यम् इति यदुक्तं तत्र कीदृश अंशाः अस्माभिः अवलोकनीयाः इति पश्यामः। सो अत्र पश्यन्ति चेत् आङ्ग्लभाषायां तु वयं जानीमः एतेषां विना वाक्यरचना न शक्यते इति वयं जानीमः। एवमेव संस्कृते अपि शब्दानां विना वाक्यं कर्तुं न शक्नुमः। एवमेव धातुरूपाणि किं भवन्ति? क्रियाम् अथवा क्रियापदं तत्र भवति। एवं धातुना सह यदि उपसर्गः योजितः भवति तदानीं किं भवति? तस्य धातोः कदाचित् अर्थव्यत्यासः भवति और sometimes the meaning will be opposite. So for example, गच्छति आगच्छति, गच्छति go, आगच्छति comes इति एवं उपसर्गयोजनेन धात्वर्थः भिद्यते। प्रत्ययाः भवन्ति तत्र त्वा तुमुन् ल्यप् इत्यादि प्रत्ययान् वयं ज्ञातवन्तः। एवमेव लकाराः भवन्ति। सो as we know in English, past tense, present tense, past continuous, present continuous इत्यादि एवं यथा लकाराः भवन्ति तथा संस्कृतभाषायामपि 10 लकाराः सन्ति। तत्र प्रत्येकं लकारस्यापि एकैकं वैशिष्ट्यं कदा उपयोक्तव्यम् इत्यादि अस्ति। एवमेव अव्ययानि सन्ति। सन्धयः, wherever we can do the sandhi, we have to do. Sandhi is nitya. So यत्र यत्र सन्धेः अवकाशः अस्ति तत्र अवश्यं सन्धिः करणीयः। एवमेव समासाः अपि यदि कर्तुं शक्नुमः तत्र करणीयं। प्रयोगाः, तत्र कर्तरि कर्मणि भावे इति प्रयोगान् वयं ज्ञातवन्तः। एवमेव तत्र आङ्ग्लभाषायामपि एक्टिव् वाಯ್स्, पैसिव् वाಯ್स् इति अस्ति। एवं संख्यायाः विषये अपि किम् ऑर्डिनल नंबर्स, कार्डिनल नंबर्स इत्यादि विषये वयं ज्ञातवन्तः। एवं एते अंशाः अनुवादकरणवेलायाम् अस्माभिः अवधातव्याः भवन्ति। तत्र कथम् इत्यादि अपि पश्यामः। तत्र वाक्यरचनाक्रमः भिन्नः भवति इति उक्तम्। वाक्यं कदा भवति? यदि क्रियापदम् इति भवति चेत् तत्र वाक्यम् इति वयं वदामः। क्रियापदम् अवश्यं भवेदेव, अन्यथा किं करोति बालकः इति वदामः चेत् ज्ञायते वा? बालकः पठति इति वदामः चेत् अस्तु बालकः पठनकार्यं करोति इति वयं ज्ञातुं शक्नुमः। एवमेव अत्र वाक्यं पश्यामः। अस्य आङ्ग्लभाषायाम् अत्र वाक्यमस्ति। किमस्ति? द बॉय रीड्स् अ बुक, द गर्ल रीड्स् अ बुक। अत्र पश्यन्तु किं पूर्वम् उक्तम्। अत्र किं भवति? क्रियापदं सर्वदा मध्ये भवति आङ्ग्लभाषायाम् इति उक्तम्। अस्य वाक्यस्य अनुवादं कुर्मः चेत् किं भवति? द बॉय इति अस्ति चेत् बालकः इति भवति। बालकः किं करोति? रीड्स् अ बुक, पुस्तकं पठति। अत्र किं जातं? पठति इति क्रियापदम् अन्ते अस्ति, पुस्तकम् इति मध्ये कर्मपदं मध्ये अस्ति। एवमेव बालिका पुस्तकं पठति। अत्र संस्कृतभाषायाम् अथवा भारतीयभाषासु क्रियापदं सर्वदा अन्ते भवति। क्रियापदम् अन्ते भवति। आङ्ग्लभाषायां क्रियापदं मध्ये भवति। अतः आङ्ग्लभाषायां कथं वाक्यरचनायाः क्रमः कथं भवति? आदौ सब्जेक्ट्, अनन्तरं वर्ब्, अनन्तरम् ऑब्जेक्ट्। तत्र एड्जेक्टिव् इत्यादि सर्वं तत्र भवति एव। परन्तु संस्कृतभाषायां किं भवति? कर्ता कर्म क्रियापदम् इति भवति। इदानीम् अत्र
आङ्ग्लभाषायाः वाक्यमेव स्वीकृत्य द बाय् रीड्स् अ बुक् इति वाक्यमेव यदि if you want to translate the same sentence in other Indian languages, then according to the Kartrupada, there is a change in Kriya Pada, the form. For example, if we take in Hindi, if we translate it into Hindi, बालक पुस्तक पढ़ता है, बालिका पुस्तक पढ़ती है इति भवति. सो तत्र पठता पठति इति तत्र व्यत्यासः भवति, क्रियापदे व्यत्यासः भवति. परन्तु संस्कृते बालकः बालिका इति अस्ति चेत् तत्र क्रियापदे व्यत्यासः न भवति. परन्तु भारतीयभाषासु व्यत्यासं वयम् अवलोकयितुं शक्नुमः. अतः लिङ्गानुगुणं भारतीयभाषासु तत्र translate the sentence from Sanskrit to Bharatiya Bhashasu अथवा English or Kannada, Telugu, whatever it is, then we have to observe the Karta and Kriyapada. अतः लिङ्गानुसारं क्रियापदस्य परिवर्तनं भवति. यदा संस्कृततः अन्यभाषासु वाक्यं परिवर्त्यते तदानीं लिङ्गं कस्मिन् लिङ्गे कर्तृपदं कस्मिन् लिङ्गे अस्ति इति अस्माभिः ज्ञातव्यम्. अकार्डिङ्ग् टु दट् वी हेव् टु चेञ्ज् द क्रियापद. एवमेव विभक्तिव्यवस्था प्रायः सर्वासु भाषासु अपि विभक्तिव्यवस्था अस्ति. यथा वयं संस्कृते तु ज्ञातवन्तः कथं भवति इति. प्रथमे प्रवेशे एव प्रथमसोपाने ज्ञातवन्तः कदा किं भवति, सम्प्रदानम्, अपादानं, करणं, कर्म इत्यादि वयं ज्ञातवन्तः. एवमेव अन्यासु भाषासु अपि भवति. यथा हिंदी भाषायां पश्यामः चेत् कर्ताने, कर्म को, करण से, संप्रदान के लिए, अपादान से, संबंध का, के, की, एवमेव अधिकरण में और अधिक पर इति एवं हिंदी भाषायां वयं द्रष्टुमः. आङ्ग्लभाषायामपि तथा किं प्रिपोजिशन्स् इति यथा उपयोगं कुर्मः. अत्र वाक्यं पश्यामः. ही इस् इन् स्कूल् इति वाक्यम् अस्ति. सो अत्र किम् अस्ति, सः शालायाम् अस्ति इति वाक्यम् अस्ति. सो हियर् वी कैन ऑब्जर्व हियर् आंग्ले किम् अस्ति, इन् स्कूल् इति पदद्वयम् अस्माभिः दृश्यते. पुनः सर्वदा किं भवति, ऑब्जेक्ट पूर्वं भवति. प्रिपोजिशन्स् ऑब्जेक्ट पूर्वं दृश्यन्ते. परन्तु संस्कृते किं भवति, संस्कृते वा अथवा अन्यासु भाषासु किं भवति, भिन्नं भिन्नं पदं न भवति, परन्तु तस्यैव विभक्ति रूपं, तत् पदं शाला इति पदं विभक्ति रूपं प्राप्य शालायाम् इति समस्तं पदं भवति. शालायां कदाचित् हिंदी भाषायां शाला में इति तत्र किं पदद्वयं द्रष्टुं शक्नुमः. कासुचित् भाषासु समस्तं पदम् अपि द्रष्टुं शक्नुमः. एवं विभक्त्यनुगुणं तत्र किं कदाचित् पदद्वयं भवति, कदाचित् समस्तं पदं भवति. एवमेव लिङ्गपुरुषव्यवस्था इति उक्तं. तत्र लिङ्गव्यवस्था तु ज्ञाता. पुल्लिङ्गे भारतीयभाषासु पुल्लिङ्गः चेत् पुल्लिङ्गः, स्त्रीलिङ्गः, नपुंसकलिङ्ग लिङ्गे कर्तृपदं भवति चेत् तदनुगुणं क्रियापदस्य परिवर्तनम् अस्ति इति ज्ञातवन्तः. परन्तु पुरुषवचनव्यवस्था कथम् इति चेत् अत्र इदानीं बॉय गोस् टु स्कूल् इति अस्ति. बॉय पुल्लिङ्गे अस्ति. बालकः एकः एव अस्ति. सः कुत्र गच्छति, शालां गच्छति इति अस्ति. अत्र द्वितीयं वाक्यं पश्यामः. बॉयस् गो टु स्कूल्, बालकाः शालां गच्छन्ति. अत्रापि किम्, आङ्ग्लभाषायां नियमः ज्ञायते, संस्कृते अपि
ज्ञातवन्तः किञ्चित् इतोपि एकवारं पुनस्मरणं भवतु। बालकः इति अस्ति, अतः गच्छति इति एकवचने एव अस्ति। बालकाः बहुवचने अस्ति, अतः गच्छन्ति इति बहुवचने भवति। I go to school. अत्र अहं शालां गच्छामि। अत्र गच्छामि इति भवति। किमर्थं? तत्र यदा अहम् इति भवति तदानीम् उत्तमपुरुषे क्रियापदं भवति। अतः गच्छामि। You both go to school. युवां शालां गच्छतः। अत्र किमस्ति? युष्मत् शब्दः अस्ति। युष्मत् शब्दः अस्ति चेत् किं भवति? मध्यमपुरुषे भवति। अतः गच्छतः। युवाम् इति द्विवचनम्। अतः किं भवति? लिङ्गानुसारं क्रियापदस्य परिवर्तनं भवति। लिङ्गानुसारं क्रियापदस्य परिवर्तनं भवति। एवमेव कर्तृपदम् एकवचने बहुवचने कस्मिन् वचने अथवा किं वचनं तस्य इति ज्ञास्यामः चेत् तदानीं वचनानुसारं क्रियापदमपि परिवर्तनं भवति। एवमेव पुरुषे तत्र अस्मत् शब्दः अस्ति चेत् उत्तमपुरुषः, युष्मत् शब्दः अस्ति चेत् मध्यमपुरुषः भवति। एवं संस्कृतभाषायां लिङ्गपुरुषवचनव्यवस्था अस्ति। अतः अनुवादकरणसमये सः अंशः मनसि स्थापनीयः भवति। इदानीं कानिचन वाक्यानि वयं पश्यामः। अत्र आङ्ग्ले वाक्यानि सन्ति। वाक्यानि सरलानि सन्ति। सो यू कैन ओन्ली ट्रान्स्लेट ऐ थिङ्क्। अभ्यासं कुर्मः। हिमांशी भगिनी। रामा गोस्, रामः गच्छति। रमा इस् देर्। रमा गच्छति। भीमा रन्स्, भीमः धावति। गोविन्दा स्पीक्स्, गोविन्दः वदति। सम्यक्। सीता टेक्स्, Sita takes I forgot the which one? नी धातुः। नी धातु। नयति। नयति। Okay. Sita नयति। The fruit falls. फलं पतति। Wind moves. Wind. वायुः चलति। वायुः चलति। अस्तु। River flows. नदीं तरति। नदीं वा? नदीं तरति। नदीत। नदी। अस्तु। नदी प्रवहति। Okay, sorry. It goes. तत् गच्छति। Okay. सम्यक्। अस्तु। धन्यवादः भगिनी। धन्यवादः। So, if you observe here, so the kriyapada is goes. Instead of gachati, we can use yati also. Ya prapane dhatum. We have learned that. So, when we use the different dhatu forms or any synonyms like that, we have to observe sometime. So, Rama gachati, Rama yati, Rama chalati. Chalati means walking. So, Rama chalati, gachati, chalati. सामान्यतया समानमेव अर्थं सूचयति, परन्तु कश्चन स्माल् डिफरेन्स् विल् बी देर्. सो धावति सम्यक् अस्ति. स्पीक्स् इत्यत्र वदति इत्यपि शक्यते, भाषते इत्यपि शक्यते. टेक्स् नयति, पतति क्लेशः नास्ति. मूव्स् इति अस्ति. तत्र किम् अस्ति इति किम् अत्र वायुः इति अस्ति. वायुः सामान्यतया यथा तस्य चलनं भवति, तस्य
वाति इति सामान्यतया उपयोगं कुर्मः, अतः वायुः वाति. रिवर् फ्लोस्, नदी प्रवहति. So here if you observe, वहति प्रवहति उभयोः क्रियापदयोः अर्थव्यत्यासः महान् अस्ति. वहति इत्यस्य फॉर एग्जांपल भारं वहति, carries a load, heavy load. भारं वहति. प्रवहति flows इति भवति. कदाचित् नदी तरति इत्यपेक्षया तरति, the meaning will be swimming, to swim, तरति. अतः नदी तरति इत्यपेक्षया नदी प्रवहति इति सम्यक् भवति. I swim इति भवति चेत् तदानीं I तरति, अहं तरामि इति सम्यक् भवति. अतः अत्र नदी प्रवहति, तत् गच्छति, तत्र क्लेशः नास्ति. अग्रे स्वर्णा भगिनी. राम राम भगिनी. राम राम राम. घी melts. घी धृतं वा धृतं घृतं सम्यक् अस्ति. धृतं melts. Melts, I don't know. द्रवति इति भवति. द्रवति. घृतं द्रवति. Two elephants graze. गजौ द्वौ गजौ चरतः. गजौ चरतः. Two stones fall. खंड stones इत्युक्ते खंड, शिलाखण्डः अथवा शिला इत्यपि स्वीकर्तुं शक्यते. शिलाखण्डौ पततः. शिलाखण्डौ पततः. शिले पतत. स्टोन्स शिले स्त्रीलिङ्ग वा? पाषाणखण्डः इत्यपि शक्यते, शिला इत्यपि शक्यते. शिले if we use शिले स्त्रीलिङ्ग. yes. खण्डौ पुल्लिङ्गाय वा? शिलाखण्डः. खण्डः पुल्लिङ्गः. शिलाखण्डौ पुल्लिङ्गः. Two cows drink. गावः. Two cows. गावौ drink. पिबतः. गावौ गावौ पिबतः. गावौ इत्यपि शक्यते. धेनु शब्दं जानन्ति चेत् धेनु इत्यपि शक्यते. धेनु पिबतः. Parents rejoice. Parents. माता पिता. Parents. पितृशब्दस्य द्विवचनं किं? पिता. पिता पितरौ. पितरौ. पितरौ सन्तुष्टः. तुष्यतः और नंदति if you take नंदतः. पितरौ नन्दतः. Parents. पितरौ नन्दतः. The two cows run. धेनु धावतः. धावतः. The boys ride. the boys. बालकाः लिखन्ति. बालकाः लिखन्ति.
बालकाः बाला सम्यक् कुर्मः बालकाः इत्येव भवतु The mountains stand. Mountains. पर्वताः पर्वताः तिष्ठन्ति. Mountains तिष्ठन्ति. सम्यक् पर्वताः पर्वताः तिष्ठन्ति तिष्ठन्ति. अस्तु धन्यवादः भगिनी धन्यवादः. So if you observe here, so why I have given 2 here means in English तत्र द्विवचनप्रयोगः भवतु इति दृष्ट्या उक्तं तत्र द्वौ गजौ इत्यपि कर्तुं शक्यते अत्र गजौ इत्येव सम्प्रति भवतु एवमेव यत्र यत्र wherever we can we know the synonyms of the words we can use that. So for example stone shilakhandaha or pashanaha shila we can use that and instead of dhenu we can use go shabda also. Pitarau ityatra mata pita ubhayoh api grahanam bhavati. So here mata cha pitarau some kim samasa will be there. So pitarau is represents both mata and pita. Nandataha tushyataha we can use the synonyms and balakaha likhanti. Samyak girayaha parvataha. So here when we use the synonym of any word we have to know the what anta of the word because so parvataha girayaha parvata is akaranta pullinga shabda so giri is ikaranta pullinga shabda so it is as we know hari shabda harihi hari harayah so in the same way girihi giri girayah parvataha akaranta shabdah asti so पर्वतः पर्वतौ पर्वताः इति भवति अतः यदा किं पर्यायपदम् उपयोगं कुर्मः तदानीं तस्य अन्तः अथवा लिङ्गं किं लिङ्गम् इत्यपि अस्माभिः अवश्यं ज्ञातव्यम् PS कृष्णन् महोदय कवयः वदन्ति नार्यः गच्छन्ति वनानि सन्ति अध्यापकाः पृच्छन्ति मातरः ददति सम्यक् धन्यवादः महोदय so here what all are in plural so नार्यः गच्छन्ति सर्वत्र किम् अस्ति बहुवचनप्रयोगः अस्ति अत्र किम् एक्सिस्ट् इत्यस्मिन् अर्थे भूधातुः अपि अस्ति अस् धातुः अपि अस्ति वनानि सन्ति is also right वनानि भवन्ति is also correct sentence अत्र instead of गुरवः you can use अध्यापकाः प्राध्यापकाः that is also fine but when they ask particularly in the sentence they will give the guru then you have to use the guru shabda only if they tell professor the professor tadanim pracharyah iti evam kadachit shabdanam upayogam अस्माभिः क्रमेण ज्ञातुं शक्नुमः एवं मातरः दा धातुः इत्यत्र कदाचित् यच्छ इति आदेशः भवति तदानीं यच्छति यच्छतः यच्छन्ति इति भवति but if you want to use the da dhatu dadati dadatah dadati dadati is correct form both you can use no problem एतावता किं दृष्टवन्तः इदानीं मध्यम उत्तमपुरुषयोः पश्यामः जानकी भगिनी त्वं पठसि युवां
लिखतः यूयं वदत् अहं गच्छामि आवां यच्छावः वयं धावामः त्वं खेलसि या त्वं क्रीडसि युवां नमथः सम्यक् धन्यवादः भगिनी धन्यवादः इदानीं संस्कृते वाक्यानि सन्ति आङ्ग्लभाषायां तस्य किं करणीयं परिवर्तनं करणीयं सुब्रह्मण्यन् महोदय नमस्ते we both नमस्ते avam pibavah we both drink we all rejoice aham sprishami I touch aham vishami I stay or I rest नास्तु प्रविशामि इति भवतु oh okay अस्तु त्वं निन्दसि you निन्दसि you point out or something like that. त्वं निन्दसि एकक्षणं त्वं निन्दसि you scold okay वयं पश्यामः we all see we see यूयं खादत you all eat सम्यक् धन्यवादः महोदय धन्यवादः so here you can use what we all or we also so sometimes we have to use we all so when we translate some paragraph anything then we have to make sure that this is plural so we should translate as Mahodaya has done we all you all like that those type of translation is good so यदा वाक्यं भवति तदानीं क्लेशः नास्ति परन्तु यथा अवगमनं भवति तथा यदि क्रियते चेत् उत्तमम् इति भाति अग्रे क्रमेण वयं पश्यामः सो इदानीं किं किम् अस्माभिः ज्ञातम् अद्य इति पश्यामः तत्र अनुवादपद्धतौ किं वाक्यरचनाक्रमः भिद्यते सो इन् आल् लैंग्वेजेस् the sentence formation is different so in almost in all the Indian languages the sentence formation will be kartru karma kriyapada according to that sentence formation will be there but in English it is quite different so kartrupadaanusaram kriyapadam parivartate so kartrupadaanusaram means according to linga and if it is bahuvachana then the kriya pada will be changes so but the kriya pada when it changes in Sanskrit it does not changes means linganugunam so balakah pathati balika pathati in Sanskrit the kriya pada remains same but in other Indian languages the kriya pada will be changing so vibhakti vyavastha in all languages there is some vibhakti what we have to karta karma the vibhakti system is there according to that we have to make the sentences and purusha vyavastha so if it is asmat shabda then uttama purusha yushmat shabda madhyama purusha and any sarvanama shabdas or namapadas then we use prathama purusha and vachana vyavastha so according to the kartru if it is karta is in ekavachana then kriya pada will be in ekavachana ayam niyamah kevalam kartari prayoge but in karmani as we learned according to karma the kriya pada is also
the linga vachana of that karma pada. So now I said for kartari prayoga only vachana vyavastha. Kartrupadam yasmin vachane asti tat vachanam kriyapadasyapi bhavati. एवम् अद्य किं ज्ञातम् अस्माभिः धातुरूपाणि कृ धातोः रूपाणि वयं ज्ञातवन्तः एवमेव अनुवादपद्धतिः कथम् अनुवादः करणीयः इति विषये ज्ञातवन्तः. So in next week instead of Wednesday and Friday we will have classes on Monday and Tuesday because we are all from Vyoma, we are all to do Samarpanam of Narayaniam in Guruvayur. So instead of Wednesday and Friday, we will have classes on Monday and Tuesday. So there is no classes on Wednesday and Friday. And if you have any doubts, you can ask. So prayaha sarvepi kim अभ्यासं कर्मणि अभ्यासं दृष्टवन्तः इति मन्ये. यदि न कृतवन्तः कृपया कुर्वन्तु. अग्रिमसप्ताहात् पूर्वम् उत्तराणि अपलोड क्रियन्ते. We will upload the answers and later you can cross check the answers whether you have done correct or wrong. And I have uploaded the previous question paper. So I trying to get the latest question papers like 2023 and 22. Once I get that, I will upload the same. So if you have any questions, you can ask me. Prashnaah santi va? So anuvada paddhatehe samanyamshaah avagataah iti manye. Avagataah va? Swarna Bhagini, is there any question? Madam, I have a question. When we translate from kartari to karmani or lot lakaras, when we use lakaras, is there a rule that when using kartari bhutakala, we have to use tavatu pratyaya only, and karmani bhutakala, we have to use ta pratyaya only? Is there any rule like that? Or we can use kartari lang lakara and karmani ta pratyaya? Is there anything like that? So all that we will learn in the next classes. So today we have started the Anuvada Paddhati. We will learn that. It is not regarding Anuvada. I had a doubt when I was doing kartari to. Okay. So as informed in earlier, if the Prayoga Parivartana you are asking mainly. Prayoga Parivartana. So if it is in Tavatu, then the Kriyapada should be in Ta only. If it is on Lakara, Kriyapada is on Lakara, then you have to use the Lakara. No, my question is, I wanted to convert from Kartari Bhuta to Karmani Bhuta. So what I did is I used Kartari Lang Lakara and Karmani Kta Pratyaya. Is it right or wrong? I don't know. I have a doubt. So actually it is not wrong, but if you are using the Lang Lakara, then you have to use the Karmani Lang Lakara only. Okay. That's all, madam. I had a doubt. Okay. Okay. Dhanyavadaha Bhagini. Thank you. Next, Amrita Bhagini. No, thank you. Dhanyavadaha. Okay. Dhanyavadaha. Krishna Kumar Mahodaya. Can we use the article or we can omit it? Mahodaya, once again, please repeat. Can we use the article or we can omit it? Articles, we can use that, Mahodaya, no problem.
And then next question is Kritavan. Can you use instead of Lang Lakara? Yes, we can use. But in the when we use the Vacha Parivartana, so Kartari to Karmani, when we change the sentence, then if Tavatu Pratyaya is used in Kartari, then in Karmani we have to use Ta Pratyaya. Okay. Dhanyavada. Okay. Vatsala Bhagini? Namaste. Can you hear Namaste. me? Yes, yes. Can you hear me? Yeah. I have two questions. One is about the Chatu Sloka that we are reading from the book. Do we have to memorize the Chatu slokas? Question number one. And secondly, the Anvaya that you are given, do they have to go in the same order or do you have to change them according to what you are taught today? The So translation, first, Anvaya. okay. First, Chatu Shloka, you have to understand the meaning of the Chatu Shloka. Memorization is not required, but they will give some Chatu Shloka and explain this Chatu Shloka. Question will be like that. So Okay. you have to know the meaning, basically. Okay. The And in 20 Chatu slokas you have done, only those 20 we have to learn, isn't it? From the textbook? yes, Ah, and in okay. Anuvada means I did not get that how you are asking. No, So today you we are have given started. the pada, you are given 2 or 3 stages. First read the sloka as it is, and then we said padakrama and then anvaya. So I want to know what is the difference between the two. So that we are doing in Anvaya Krama, right? In Ah, Ramayana Shloka based. Yes, That yes. is different and Ah. Chatu Shloka is different. Oh, Chatu sloka now I understood that I don't have to by heart only to learn them, the meaning. So I should know the overall meaning. That's correct. No, for this Anvaya and Padavibhaga, what is the difference between the two of them? Anvaya and Padavibhaga. So Padavibhaga is Acha. basically we split the words. Whatever Okay. the shloka is there, we split the words as it is. According to the shloka, we split the word. But in Anvaya, we arrange the words how the sentence should be there. We arrange Okay, the okay. same words in a sentence Okay. formation. Sentence form. Okay, okay. That and these are only sloka that you learned from the textbook or anything outside also will come. No, these will be come from the textbook only. Okay, okay. Thank you. Because I was a little confused when I was reading Ramayana sloka outside in another book. So I was wondering how to do that because that sloka was not in our textbook, Parichaya textbook that we have got. So No, wanted to from textbook only the questions will come. And last question is, when are the exams likely to be in the month of April or February? That I don't know, Bhagini. We have to check with Samskrita Bharati. Acha, okay. Now again, do we have to write to them or they will announce it by on their own or we have to ask You for can them? once you can check with them. And once they confirm, you'll get the dates, whether it is April or February, like that. Okay. Thank you very much. So I'll now I'm trying to do the little bit of revision which I missed earlier and also with your notes. So I hope I'll be able to do a good paper and understand. I'm able to appreciate the sloka that I'm reciting with the how to understand the sandhis. But some places the sandhis are very confusing. So that is what how to make it better. I'm just wondering. Okay. Practice well, Bhagini. Okay. Namaste. Dhanyavadaha. Koham Mahodaya, any question? Hello, am I Okay. audible? Yes, Hello. I got your question. Okay. So next week, instead of Wednesday and Friday, classes will be on Monday and Tuesday. So next week classes will be on Monday and Tuesday. Okay. Thank you. Dhanyavadaha. Subramanian Mahodaya.
एकं प्रश्नमस्ति अनुवादपद्धतिः परीक्षासमये कथं प्रश्नानि सन्ति how it will be asked? So I will check and inform in the next class, Mahodaya. Sure. अस्तु. ओके, तर्हि प्रश्नाः समाप्ताः इति मन्ये। सम्यक् अभ्यासं कुर्मः। किं कर्मणि एक्ससैजस् यदि न कृतवन्तः चेत् कृपया कुर्वन्तु। अग्रिमसप्ताहात् पूर्वं उत्तरं तत्र अप्लोड् कुर्मः। यू केन् क्रॉस् चेक् द आन्सर्स्। धन्यवादाः। राम राम राम।